चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तं वन्दे गुरु परम्पराम्। परम सम्माननीयाः व्यासश्री परिवारस्य महामान्याः सदस्याः विद्वांसः संस्कृत मातुः योग्यतमदायदाः शास्त्र संरक्षणे बद्धादराः आचार्याः आचार्याश्च व्यासश्री ज्ञानदीप कार्यक्रमस्य इयम् अम्लानधारा प्रायश वर्षत्रयात् प्रारब्धा अद्यावधि अविच्छिन्नधारया इयं प्रवहति। इयं ज्ञानधारा भारतीय संस्कृति संरक्षणार्थं संस्कृत मातुः संपोषणार्थं भारतीय ज्ञान परंपराय संवर्धनार्थमेव अस्माभिः आयोजिता। भवन्तः सर्वे जानन्ति सनातन धर्मस्य द्वैतवादे राधा कृष्णयोः रससञ्चार संपर्के वयं सर्वे तद्गत प्राणाः। अस्मिन् क्रमे वस्तुतः साधारण जनानां कृते राधा एका नायिका। राधा श्रीराधा राधा गोविंद राधा माधव इत्यादि प्रयोगः प्रायशः अस्माकं पुराणशास्त्रे साहित्यशास्त्रे क्रियते एव। तत्र केयं राधा किमर्थं भगवतः कृष्णस्य परमतत्त्वेन ज्ञानमयतत्त्वेन एव राधायाः संयोजनम्। अस्मिन् क्रमे यत् सूक्ष्म दर्शनं वर्तते वा यत् या सूक्ष्म दृष्टिः वर्तते तां दृष्टिमुरीकृत्य अयं तावत् प्रयासः अद्य यत् आचार्यः गौरप्रिया दास महोदयः वयं सर्वे जानीमः आचार्याणां विस्मयकतान चित्तम् आचार्याणां राधा तत्त्वे तल्लीनता। राधा तत्त्वस्य कृते आचार्याः एव दत्तप्राणा। अतः अस्माकम् अनुरोधः यत् आचार्याणां मुखारविन्दात् वयं तावत् श्रुष्यामः यत् श्रीराधा तत्त्वविमर्श भारतीय ज्ञान परंपरायाः एक अविच्छिन्न अंग। आगच्छन्तु अद्य आचार्याणां गौरप्रिया दास महोदयानां परिचयस्य आवश्यकता नास्ति। सदाशिव परिसरे सर्वदर्शन विभाग मुख्याः अपि च वरिष्ठ आचार्याः अस्माकं सर्वेषां प्रियतमाः आचार्याः गुरवः आचार्य हरिकृष्ण महापात्र महोदयानां गृहस्थाश्रमस्य विजयिनी काचित् शक्तिः तैव शक्तिस्वरूपां तां वयं तावत् स्वागतं कुर्मः। अद्य तासां मुखारविन्दात् एव वयं सृष्ट्यामः श्रीराधातत्त्वविमर्शः। आदौ दुर्गाकर्णरथ महोदयः सम्प्रार्थ्यन्ते यत् मङ्गलवाक्यम् उपस्थापयति। अतः श्री गुरुभ्यो नमः। हरिः ओम्। इदं विष्णुर्विचक्रमे त्रिधानि दधे पदम् समूढमस्य पाग्नो सुरे स्वाहा विष्णोन्नृकं वीर्याणि प्रवोचयः पार्थिवानि विममे रजाग्ंसि यो अस्कौहायदुत्तरग्नो सधस्थं विचक्रमाणस्त्रेधोरो वायोष्णवे त्वा दिवो वा विष्ण उत वा पृथिव्यामहो वा विष्ण उरोरन्तरिक्षात्
उभाहि हस्तावसूना प्रणस्वा प्रयच्छ दक्षिणादोत सव्यात् विष्णवे त्वा विष्णोरराटमसि विष्णोस्नप्त्रे स्थो विष्णो अस्योरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा हरिः ओम्। ओ नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्याम जगन्नाथाय ते नमः। अभिमान्यः महर्षि वेदव्यास राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्र पक्षतः समायोजितायाः भारतीय ज्ञान परंपरा इति कार्यक्रमस्य सभापतयः अस्माकं समेषाम् आचार्याः प्रातस्मरणीयाः भारतमातुः योग्यपुत्रेषु अन्यतमाः बहूनां विश्वविद्यालयानां कुलपतिचराः भारतायनं विश्वायनं प्रभृतीनां महाकाव्यानां रचयितारः आचार्याः हरेकृष्ण सत्पथि महोदयाः जेषाम् अनुप्रेरणया जेषाम् अनुकम्पया अयं कार्यक्रमः प्रचलति भवन्तः सर्वे जानन्ति। तेषां कार्यक्रमस्य आदौ स्वागतं करोमि, तेषां चरणकमलयोः नतिततिः विनिवेदयामि। पुनश्च अपरे ये भवन्ति अस्माकं समेषां गुरवः श्री जगन्नाथ संस्कृत विश्वविद्यालयात् लब्धवसराः विद्वत्तल्लजाः कवि पुंगवाः कवि कोकिलाः अनेकेषु शास्त्रेषु कृतभूरि परिश्रमाः अस्माकम् आचार्याः प्रमोद चंद्र मिश्र महोदयाः अत्र जे प्रति रविवासरम् आगत्य समेषाम् आनुष्ठानिकरूपेण स्वागतं कुर्वन्ति तेषामपि अत्र अहं कार्यक्रमस्य प्रारम्भे स्वागतं करोमि, अभिवन्दनं करोमि, तेषां चरणकमलयोः नतिततिः विनिवेदयामि। अस्य कार्यक्रमस्य ये भवन्ति समन्वयकाः वस्तुतः ते भवन्ति छात्रवत्सलाः, छात्राणां कृते दत्तप्राणाः, छात्राणाम् उपकारार्थं सदैव ते यतमानाः सन्ति। ते भवन्ति आशु कवयः, प्रसिद्धाः आलङ्कारिकाः बुद्धेश्वर षडङ्गी महोदयाः, तेषामपि अत्र अहम् अभिवन्दनं करोमि। अस्य कार्यक्रमस्य निर्विघ्न परिसमाप्त्यर्थं शृङ्गेरी प्रदेशतः अस्माकम् अनुजकल्पाः दुर्गाशरणरथ महोदयाः प्रति रविवासरं वैदिक मंगलाचरणं उपस्थापयन्ति, तेषामपि अत्र अहम् अभिवादनं करोमि। महदिदं सौभाग्यम् अद्य ये भवन्ति अस्माकम् आधारपुरुषाः ताः भवन्ति अस्माकं समेषां परिचिताः। पुरी नगरे अवस्थितस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य सर्वदर्शन विभागस्य विभागीय मुख्याः प्रोफेसर गौरप्रिया दास महोदयाः ताः भवन्ति साक्षात् भागवत प्राणाः। भागवत चर्चायां जासां समयः अतिवाहितो भवति। भवन्तः जानन्ति अत्र जे सर्वे सन्ति अस्माकं प्रातः यः कार्यक्रमः प्रचलति श्रीमद् भगवद गीता इदानीं हिंदी भाषया प्रचलति गीता के साथ जागरण इति कार्यक्रमे ताः आगत्य अस्माकं समेषां मनसि यः प्रश्नः आगच्छति भगवत तत्त्वम् आधारीकृत्य अथवा भगवतः स्वरूप विषये ब्रह्मणः स्वरूप विषये तेषां प्रश्नानां ताः महोदयाः समाधानं कुर्वन्ति इति हेतोः महदिदं सौभाग्यम् अत्र जे सर्वे सन्नद्धाः सन्ति संयोजिताः सन्ति तेषां महत् भाग्यम् अहं कथयामि। तादृशाः आचार्याः अस्माभिः सह संयोजिताः सन्ति अस्माकम् आमन्त्रणं स्वीकृत्य। तासाम् अद्य आलोच्य विषयः वर्तते राधा तत्व विमर्शः। वयं जानीमः अस्माकं भारतीय संस्कृतौ राधे कृष्ण हरे कृष्ण एवं प्रकारेण तत्र या उक्ति वर्तते तत्र कथं राधा तत्वं वयं राधायाः नाम कथं वयम् आदौ उच्चारयामः अस्मिन् विषये बहवः प्रश्नाः भविष्यन्ति, बहवः अत्र बिन्दवः सन्ति। ताः महोदयाः सर्वान् बिन्दून् अत्र उपस्थापयिष्यन्ति इति मन्ये। इति हेतोः व्यासश्री परिवार पक्षतः तासाम् अहं कार्यक्रमस्य प्रारम्भे आदौ अभिवन्दनं करोमि, तासां चरणकमलयोः नतिततिः विनिवेदयामि। अत्र बहवः
शोधछात्राः बहवः मार्गनिर्देशकाः बहवः श्रोतारः संयोजिताः सन्ति। अद्य मन्ये अस्माकम् आचार्यः प्रमोदचन्द्र मिश्र महोदयः न सन्ति, न सन्ति। साक्षात् विषयं प्रति गमिष्यामि। अपि च अस्माकं सभापतयः अपि इदानीम् अनुपस्थिताः सन्ति इति हेतोः ते मध्ये आगमिष्यन्ति, किन्तु इदानीं तु विषयमेव श्रुष्यामि। अस्तु, तर्हि वयं साक्षात् विषयप्रवेशं कुर्मः। इदानीम् अहम् अनुरुन्धे अस्माकम् आचार्यः गौरप्रिया दास महोदयः भवत्यः भवतीनां विषयम् उपस्थापयन्तु इति। महोदय। एवं जयन् मेघे मेदुरमम्बरं वनभुव श्यामास्तमालतमे नक्तं भीरुरयं त्वमेव तदिमं राधे गृहं प्रापय इत्थं नन्दनिदेशसो प्रत्वद्य कुञ्जद्रुमे राधा माधवयो जयन्ति यमुना कूले रह केलय राधा कूले रह केलय वन्दे नन्द ब्रजस्त्रीणां पादरेणुमभिक्ष्णस यासां हरिकथोद्गीतं पुनाति भुवनत्रयं यासां हरिकथोद्गीतं पुनाति भुवनत्रयं। जय जय। नमस्ते भाई। महर्षि व्यासदेव राष्ट्रीय प्राच्यविद्या गवेषणा केन्द्रस्य व्यासायन ट्रस्ट परिचालित व्यासश्री शतज्ञानदीप व्याख्यानमाला कार्यक्रमे तृतीय पुष्पम् इति अस्मिन् अधिवेशने भारतीय ज्ञान परंपरा इति मुख्ये विषये श्री राधा तत्व विमर्श इति प्रकरणमाश्रित्य अद्यतनीयः उपन्यासः भवतां पुरतः उपस्थाप्यते। अत्र समुपस्थिताः विद्वत्तल्लजाः सर्वेषां मदीयाः गुरुचरणाः आचार्याः प्रोफेसर शतपथी महोदयाः ये च राष्ट्रीय संस्कृत विद्यापीठस्य किस् विश्वविद्यालयस्य कुलपतिचराः आचार्याः प्रमोदचन्द्र प्रोफेसर प्रमोदचन्द्र मिश्र महोदयाः अनुपस्थिताः अपि सद्यः आगन्तारः विद्यन्ते चेत् तेषां चरणकमलेषु नतिततिः समन्वयकाः छात्रवत्सलाः विस्तृतकीर्तयः आचार्याः बुद्धेश्वर षडङ्गी महोदयाः ये च भारतं प्रसिद्धाः शतज्ञानदीप व्याख्यानमालायाः आविष्कारकाः एते संयोजकाश्च प्रोफेसर प्रशांत महाला महोदयाः अन्वर्थ संज्ञकाः श्रद्धेयाः मंगलाचरण विधायिनः अस्माकं श्रद्धेयाः डॉक्टर दुर्गाचरण रथ महोदयाः समे अपि अत्र समुपस्थिताः विद्वांसः विदुष्यः शोधछात्राः समेषां कृते अभिनन्दनं विज्ञाप्य साक्षात् विषय प्रवेशं करोमि। अयमेव विषयः विशालः विषयः यदि कदाचित् मासावधि कालः अस्य विषयस्य विवेचनं क्रियते तर्हि कदाचित् अस्य सामान्यतया अस्य परिष्करणं भवितुम् अर्हति, किन्तु अल्पीयसि काले विशालस्य अस्य विषयस्य माने एकामपि दिशं स्प्रष्टुं न अर्हे। तथापि आचार्याणां समन्वयकानां बुद्धेश्वर षडङ्गी महोदयानाम् अनुरोधेन तेषाम् आदेशं च अङ्गीकृत्य मदीया इयं प्रवृत्ति मन्ये भवतां समीपे उपहासास्पद न भवेत्। किमर्थं विशालस्य विषयस्य खाली स्थालिपुलाकन्यायेन एव मया कथयिष्यते इति, मया परिवेषणं कारयिष्यते इति सत्यम्। तत्र मया ये बिन्दवः चिताः तेषां
तान् बिन्दून् आदौ उपस्थापयामि। कदाचित् बिन्दवः यदि परिष्कृताः न स्युः, अग्रे कदाचित् विदुषां भवतां मानसिकस्तरे एव परिष्करणं स्यात्, नूनं ग्रन्थाध्ययनमाध्यमेन शास्त्रीयचर्चामाध्यमेन च। तर्हि तत्र बिन्दवः सन्ति ब्रह्मशक्तिषु श्रीराधा परब्रह्मणः सर्वशक्तिमयत्वम् आदौ प्रथमबिन्दुः। शक्तेः विविधता, तत्र ब्रह्मशक्तिषु श्रीराधायाः परममुख्यत्वं, श्रीराधा शब्दार्थ विवेचनं, पुनः वैदिक वाङ्मय श्रीराधा, पुराणेषु श्रीराधा, प्रादिन्याः सार श्रीराधा, बहिरङ्गासक्तेः स्वामिनी श्रीराधा, वैष्णव चिन्तने श्रीराधा, चतुसम्प्रदायेषु श्रीराधा, श्रीमद्भागवते श्रीराधा, संस्कृत साहित्ये श्रीराधा, उत्कलीय काव्येषु श्रीराधा, वंगीय काव्येषु श्रीराधा, श्री जगन्नाथ भक्तानां चिन्तने श्रीराधा, श्री शङ्कराचार्यस्य भावनायां श्रीराधा इत्येते विषयाः। तर्हि तत्र आदौ अस्माकं आदौ ब्रह्मणः सर्वशक्तिमयत्वं, तत्र श्रीराधा शक्तिरूपा अस्ति इति विवेचनम् अग्रे आगमिष्यति। अतएव ब्रह्मणः सर्वशक्तिमयत्वं तत्र श्रीमद्भागवतं वक्ति, यस्मिन् विरुद्धमतयो ह्यनिसम्पतन्ति विद्यादय विविधशक्तय आनुपूर्व्यात् तद्ब्रह्म विश्वभवमेकमनन्तमाद्य मानन्दमात्रमविकारमहं प्रपद्ये। यस्मिन् विरुद्धमतयो ह्यनिसम्पतन्ति, यस्मिन् भगवति परमात्मनि परब्रह्मणि श्रीकृष्णे विरुद्धमतयः अहर्निसम्पतन्ति, अर्थात् कदाचित् क्रोधवशेन असुरसंहारं कुरुते, कदाचित् भक्तवात्सल्यस्य सातिशयं स्वीकुरुते, कदाचित् भक्तदोषं सामान्यमपि न स्वीकरोति, कदाचित् सामान्यमपि दोषं आधिक्यत्वेन विचिन्त्य अधिकं दण्डं ददाति, कदाचित् गुणगणधन्योऽयं प्रिया स्वकीय प्राणप्रियाणां पश्चात् अनुगमनं कुरुते, स्मरगरल खण्डनम् इत्यादि वृणुते, कदाचित् प्रियाः वने त्यक्त्वा कदा कुञ्जे आत्मानं गोपयति। एवं विरुद्धमतय कदा ह्यनिसम्पतन्ति विद्यादय विविधशक्तय आनुपूर्व्यात्, विविधशक्तयः आनुपूर्व्यात् यस्मिन् विरुद्धमतयः आगच्छन्ति, तद् ब्रह्म विश्वभवमेकमनन्तमाद्यं भव अस्य भवरूपस्य संसारस्य मूलं जन्माद्यस्य यतः इति सूत्रात् अखिलस्य अस्य जगतः कार्यकारणरूपत्वेन संगतिं लभते यः भगवान्, अयमेव आनन्दस्वरूपम्, आनन्दमात्रम् अविकारमहं प्रपद्ये। अयं परमात्मा, अयं भगवान् आनन्दस्वरूपः। अयम् आनन्दस्वरूपः इति न, सच्चिदानन्दस्वरूपं, सत्स्वरूपमपि चित्स्वरूपमपि आनन्दस्वरूपमपि, किन्तु आनन्दस्वरूपम् अस्य मौलिकं स्वरूपं। सत्स्वरूपम् इति कथनेन अयम् आधाररूपः सम्पूर्णस्य ब्रह्माण्डस्य, सम्पूर्णस्य चतुर्दश ब्रह्माण्डस्य, अनन्तकोटिब्रह्माण्डस्य अयम् आधाररूपः। चित्स्वरूप इति कथनेन निखिलस्य ज्ञानस्य इदं ब्रह्म परिप्रकाशकम्, अयं परमात्मा प्रकाशकः। वाच्य सर्वेश्वर देव वाचकः प्रणव स्मृतः, अयं प्रणवार्थ स्वरूपः भगवान् परमात्मा कदाचित् श्रीकृष्ण रामादि स्वरूपेण जगति आत्मानं आविष्कृत्य जगताम् उपकारं साधयति। अतएव आनन्दम अयम् अविकारः। अविकार इति कथनस्य अयमेव अभिप्रायः। कदाचित् कतिचनः आत्मानं ब्रह्मज्ञानित्वेन प्रतिपादयन्तः अवतारस्वरूपं विकारित्वेन मन्यमानाः वर्तन्ते। तन्मतम् अपाकृत्य अयं श्लोकः प्रभवति किल, आनन्द अविकारं यथा चिन्तामणि अविकारत्वेन अनंत सुवर्णं प्रसूते, तथा अयं परमात्मा अनंत स्वरूपं स्वीकृत्य अविकार्यत्वेन आत्मनि अविकार्यत्वेन तिष्ठति एव। आनन्दमात्रम् अविकारमहं प्रपद्ये। एवं
भगवान् निखिलस्य निखिलेषां शक्तीनाम् आधारस्य रूपः विद्यते। किञ्च तत्र भगवान् शक्ति संयुक्तः, भगवान् शक्तिं विना किमपि कर्तुं न प्रभवति। अतएव शक्ति एव यथा बह्नि तद्दाहिका शक्ति इति अनयोः न कश्चन भेदः विद्यते। वस्तुतः य एव बह्नि स एव दाहिका शक्ति। अर्थात् यद्यपि सूर्यकान्तमणि संयोगेन शक्ति शक्तिमतः भेदोऽपि अस्ति, किन्तु सैव भेद अभेदाय एव। अतएव अचिन्त्य भेदाभेदः कदाचित् भेदत्वेन कल्पयितुं न शक्यते, अभेदत्वेन अपि कल्पयितुं न शक्यते इति श्रीमन्महाप्रभुणाम् इदम् अभिमतम्। अतएव यथा बह्नि तद्दाहिका शक्ति, यथा चन्दन तद्गन्धयोः भेदः नास्ति, विद्यमानोऽपि भेदः, विद्यमानेऽपि भेदे भेद नास्त्येव, तद्वदेव तर्हि भगवान् योगमायां वा भवतु, ह्लादिनीं वा भवतु, संवित् शक्तिं वा भवतु, कदाचित् स्वीकृत्य स्वकीयं लीलां वितनुते। अतएव भगवान् तत्र श्रीरासपञ्चाध्याय्याः प्रारम्भे भगवान् अपि ता रात्रि भगवान् शरदोत्फुल्लमल्लिकाः विख्यरन्तुं मनश्चक्रे योगमाया समुपाश्रित। भगवान् अपि ताः रात्रि शरदोत्फुल्लमल्लिकाः रात्रिः अनेकाः तत्र रात्रयः ताः रात्रिः दृष्ट्वा भगवान् शरदोत्फुल्लमल्लिकाः रात्रिः दृष्ट्वा तत्र भगवतः रमणेच्छा प्रकटिता जाता। भगवान् अपि ता रात्रि शरदोत्फुल्ल मल्लिका विख्यरन्तुं मनश्चक्रे रन्तुं मनः चक्रे। अतएव किं करिष्यति भगवान्? योगमायाम् आश्रितः कार्यं करिष्यामि इति संकल्पं कुरुते, योगमायाम् उपाश्रित। अतएव योगमायां भगवती संधिनी शक्तिं भगवान् आश्रित्य स्वकार्यं कुरुते। एवं भगवान् सदैव शक्तेः अधीनेन तिष्ठति। शक्तिं विना भगवतः किमपि कार्यं कोऽपि संकल्पः किमपि तत्र चिन्तनं कदाचित् भवितुं न सम्भवति। अतएव तत्र आचार्येण अस्माकं पूर्वसूरिणा शङ्कराचार्येण इदमुक्तं शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देव न खलु कुशलः स्पन्दितुमपि। अय्यो शक्ति प्रणन्तुं स्तोतुं वा कथमकृत पुण्य प्रभवति अतस्त्वं महाराज हरिहर विरिञ्चादिभिरपि एवं स्तौति शङ्कराचार्यः। भगवती अभिप्रायः भवति शिवः यदा शक्त्या युक्तः भवति तदा किं कुरुते? अयं कार्यं कुरुते। नचेत् अयं देवः यदि शक्त्या संयुक्तः न भवति तर्हि कुशलः अपि स्पन्दितुमपि न अर्हति, किमपि स्पन्दनमपि न कर्तुं प्रभवति। अतएव शक्तेः तादृशं किमपि वैशिष्ट्यम् अस्ति। अतएव ताः शक्तयः कियत्यः काः ताः शक्तयः इत्यत्र सर्वत्र पुराणेषु आलोचनं विद्यते। परास्य शक्तिः तत्र श्वेताश्वतरे परास्य शक्तिर्विविधैव श्रूयते स्वाभाविकी ज्ञानबल क्रिया च। भगवतः परा अस्य शक्ति स्वाभाविकी शक्ति स्वज्ञानबल क्रिया शक्ति स्वाभाविकी ज्ञान शक्ति स्वाभाविकी बल शक्ति स्वाभाविकी क्रिया शक्ति। भगवतः एषा स्वाभाविकी शक्ति एताः स्वाभाविक्य शक्तयः किं कुरुते? पराशक्तयः एता स्वरूप शक्ति इति उच्यते। एषा स्वरूप शक्ति परा इति उच्यते। तत्रापि पुनश्च मायां तु प्रकृतिं विद्धि मायिनं तु महेश्वरं। माया इति काचित् शक्ति अस्ति, सा अपि बहिरंगा शक्ति अस्ति। अतएव परा शक्तिरपि भगवतः विद्यते काचित्, अपरा शक्ति अपि माया शक्ति नाम्ना उच्यते। तत्र भगवद्गीतायाम् अपि भूमिरापनलवायु खङ्मना बुद्धिरेव च अहंकार इति अंमे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूता महाबाहो य एतं धार्यते जगत्। तत्रापि पराशक्तित्वेन भगवतः स्वरूपशक्ति, पुनः तत्र क्षेत्रज्ञा शक्ति अपि जीवशक्तिरपि तत्र पराशक्तित्वेन निगदिता। अपि च भूमिरापनलवायु खङ्मना बुद्धिरेव च अहंकार इति अंमे भिन्ना प्रकृतिरष्टधा अपरायं शक्ति भूमि
अनिल अनल आकाश पृथ्वी जल तेज वायु आकाश मन बुद्धि अहंकार इति याः जगतः प्रकृत माने कारणानि तानि कारणानि भवन्ति अपरासक्तेः परिप्रकाशानि अतएव ताः अपरासक्तयः पराशक्त स्वरूप शक्ति अग्रे पुनः विष्णु शक्ति परा प्रोक्ता क्षेत्रज्ञाख्या तथा परा अविद्या कर्म संज्ञान्या तृतीया शक्ति रिच्यते विष्णु शक्ति परा प्रोक्ता अर्थात विष्णु शक्ति पराशक्ति अपराशक्ति क्षेत्रज्ञा शक्ति इति नाम्ना त्रिधा प्रकल्पिता परा प्रोक्ता नाम पराशक्ति स्वरूप शक्ति श्रेष्ठा शक्ति पुनः क्षेत्रज्ञा शक्ति भवति जीव शक्ति क्षेत्रज्ञ अथवा अस्याः शक्तेः नामान्तरं भवति तटस्थ शक्ति तटस्थ शक्ति इत्यस्य अभिप्रायः भवति तटे तिष्ठति इति तटे तिष्ठति नाम यथा तट इति कथनेन जलस्य नातिदूरं पुनः स्थलभागस्य नातिदूरं तत्र उपलभ्यते स्थलभागस्य सकाशात् नधिक दूरे वर्तते तटः पुनः जलभागादपि नाधिकदूरे वर्तते तटम् अतएव तटस्थ जीवशक्ति मायायाः शक्तेः सकाशात् अधिकं दूरे न तिष्ठति भगवतः सकाशात् पराशक्तेः परब्रह्मणः सकाशादपि दूरे न तिष्ठति अयं मध्यवर्ती एव विद्यते कदाचित् माया द्वारा आकर्षिता सन् अयं यदा गच्छति तदा माया पंके पतितः चतुरशीति लक्ष्य जोनिषु भ्रमणं कुरुते यदा भगवत् सन्निकृष्टतां लभते तदा पुनः चरण कमल चंचरिकतां प्राप्नोति एवं ऐसा भवति क्षेत्रज्ञा शक्ति अविद्या कर्म संज्ञान तृतीया शक्ति जा अविद्या कर्म शक्ति सा भवति तृतीया कृष्णेर स्वरूप अतएव स्वरूप शक्ति हयतिने रूप आनंद चढ़ादिनी सदंसे संदिनी जिदंसे संबिति जारे ज्ञान करी मानी ह्लादिनी संबिति त्रयिका ह्लादिनी संदिनी संबि त्वयिका सर्व संशय ह्लाद ताप करी मिश्र त्वयि न गुण वर्जिते अर्थात ह्लादिनी संदिनी संबिति तिस्रः शक्तयः भगवतः परमात्मन परब्रह्मणः स्वरूप शक्तयः सत्स्वरूपेण आधार शक्ति चित्त स्वरूपेण ज्ञान शक्ति और ह्लादिनी स्वरूपेण आनंद स्वरूपेण ह्लाद शक्ति चेन्मय किम आनंद शक्ति एवं ह्लाद ताप करी मिश्रा तोयि न गुण वर्जिते माया शक्ति भवति ह्लाद करी पुनः भवति ताप करी सुखम ददाति दुखम च ददाति जीवम सुखम ददाति दुखम च ददाति ऐसा माया शक्ति तोयि गुण वर्जिते न तिष्ठति ऐसा गुणमयी माया अतएव ऐसा गुणमयी माया तोयि न तिष्ठति अतएव ऐसा बहिरंगात्वेन उच्यते बहिरंगन बहिः अंगम जस्य बहिः तिष्ठति भगवतः सकाशात् ऐसा बहिः तिष्ठति अतएव ऐसा बहिरंगा तिष्ठति एवं तासु शक्तिषु श्री राधा किंभूता शक्ति इति अस्माकम् आलोच्यः विषयः तत्र भगवद्गीतायां यद् भूमिरापनल इत्यादि अस्माभिः आलोचितम् एतदनन्तरं कृष्ण के आह्लादे श्री राधा सत्स्वरूप सत्शक्तेः कार्यं भवति आधार शक्ति जा आधारत्वेन पीठशक्तित्वेन भूमि पृथ्वी शक्तित्वेन भगवतः लीलां भगवत कर्म च कारयति ऐसा भगवती विमला शक्ति चित्त शक्ति ज ऐसा भगवती सरस्वती शक्ति ब्रह्मण भगवतः श्री नारायणस्य चित्शक्ति सरस्वतीत्वेन सदैव चित्शक्ति सरस्वतीत्वेन उच्यते अतएव कदाचित् अस्माकं सामान्य जनानां भ्रमः भवति सरस्वती कस्य अर्धांगिनी इति कदा कश्चन पृच्छति एषा नारायणस्य अर्धांगिनी वा ब्रह्मणः वा तथा कथा नास्ति कथा अस्ति ब्रह्मणः जा ज्ञान शक्ति सा सरस्वतीत्वेन भारतीत्वेन उच्यते वाणीत्वेन उच्यते अतएव ब्रह्मणः ब्रह्म वेधसः या चित्शक्ति सा अपि सरस्वती नारायणस्य या चित्शक्ति ज्ञानशक्ति सा अपि सरस्वती
परमार्थ जगति ज्ञान शक्ति सा भाषा रूपा सा वाणी रूपा सा गिर्वाण रूपा सा सरस्वती रूपा ब्रह्म विषये कश्चन भेदः नास्ति। कदाचित् अयं कृष्ण रूपं तनुते, कदाचित् राम रूपम् अवतारादिषु, कदाचित् नारायण शरीरे, कदाचित् सृष्टिकाले ब्रह्मस्वरूपम् अंगीकृत्य वेदस् ब्रह्मस्वरूपं हिरण्यगर्भस्वरूपम् अंगीकृत्य प्रलयकाले भगवतः शिव स्वरूपम् अंगीकृत्य एष परमात्मा प्रभवति। अतएव शक्तिरपि एका शक्तिमान् अपि एकः एव। अतएव ह्लादिनी शक्त्याः किं कार्यम् इत्यत्र आनन्द दानं। कस्मै आनन्दं ददाति? ब्रह्मस्वरूपम् आनन्दं ददाति। तर्हि ब्रह्म निखिलस्य आनन्दस्य उच्चं भवति। पुनः तदेव ब्रह्म आनन्दयति का न सा ह्लादिनी शक्ति आह्लादे नामो ह्लादिनी सेई शक्ति द्वारे सुखे आस्वादे आपनी सुख रूप कृष्ण करे सुख आस्वादन। कृष्ण किं भूतं? न सुख रूपम् अस्ति, आनंद स्वरूपम् अस्ति। अयं पुनः कृष्णः आनन्दं स्वीकरोति यस्याः सकाशात् सा भवति ह्लादिनी शक्ति। सुख रूप कृष्ण करे सुख आस्वादन भक्त गणे सुख दिते ह्लादिनी कारण। ह्लादिनी सारांश तार नाम प्रेम। ह्लादिन्याः यः सारः, सार इति कथनेन निर्यासः, तथा दुग्धस्य क्षीरस्य सारमस्ति घृतं सर्पि। एवं ह्लादिन्याः आनन्दस्य यः सारः अस्ति अयमेव सारः। सार अस्य सारस्य नाम भवति प्रेम। आनंद ह्लादिनीर सारांश तार नाम प्रेम आनंद चिन्मय रस प्रेमेर आख्यान। आ प्रेम रूपा श्रीमती श्री राधा ठाकुरानी, ए राधा ठाकुरानी सा भवति प्रेम प्रेम्णः स्वरूपमेव। अतएव ह्लादिनी सुखं ददाति। यदा भगवान नारायण स्वरूपेण अवतरति तदा ह्लादिनी स्त्री लक्ष्मी नारायणी सिंधुसुता भवति। यदा भगवान शिवस्वरूपं स्वीकृते तदा त्रिपुरा सुंदरी भगवती जगदम्बा पराम्बा तस्य ह्लादिनी। यदा भगवान साकेतनाथ तनुं स्वीकुरुते तदा जनकतनया श्री भगवती जानकी जी तस्य ह्लादिनी शक्ति। भगवान जदा परस्वरूपं श्री कृष्णाख्य परब्रह्म स्वरूपं स्वीकुरुते तदा श्री राधा तस्य ह्लादिनी शक्ति। एवं तर्हि कालह्लादे एवं तर्हि लौकिक आनन्दमिति कथनेन किमिति? यदि लोकः संसारे अपि किमपि कमपि आनन्दं स्वीकुरुते तर्हि तत्र किम् आनन्दं जा ददाति? यस्मात् पदार्थात् वा आनन्दः भवति तदेव ह्लादिन्याः सैव किम् ह्लादिन्याः स्वरूपं तस्य भगवद्गीतायाम् आनन्द तत्र लौकिक आनन्द परमार्थ आनन्द इति अनयोः कश्चन विशिष्टं पार्थक्यं तत्र प्रदर्शितमस्ति। यथा लोके दृश्यते किं माने भवन्तः जानन्ति मरीचिका जल इति अनयोः यथा पार्थक्यमस्ति, सुवर्ण लवणयोः यथा पार्थक्यमस्ति। यथा किमपि चाकचक्यं गृहीत्वा आपणे पदार्थाः मिलन्ति सुवर्णवत् प्रतीयन्ते किन्तु तानि सुवर्णानि न भवन्ति। सुवर्णानि तु ज्वेलरी मध्ये प्राप्यन्ते एव, अतएव सुवर्णानि तानि न भवन्ति। प्रदर्श्यमानाः अपि पदार्थाः एकरूपतया कदाचित् भ्रान्तिदशायां प्रतिपादिताः अपि विषयाः कदाचित् आनन्दस्वरूपं न ददति, आनन्दस्वरूपं न प्राप्नुवन्ति इति अर्थः। तत्र भगवद्गीतायां ये हि संस्पर्शजा भोगा दुःख योनय एवसि आद्यन्तवन्त कौन्तेय न तेषु रमते बुधः। संस्पर्शजाः भोगाः ये संस्पर्श येषां भोगानां सकाशः संस्पर्श सकाशः सुखं भवति। कदाचित् यदि पदवी सकाशात् सुखं प्राप्यते तर्हि पदवी संसर्गेण, यदि पत्नी सकाशात् सुखं प्राप्यते तर्हि पत्नी संसर्गेण, यदि भोजनं भोज्यवस्तूनां सकाशात् सुखं प्राप्यते तर्हि तेषां संसर्गात्। एवं जगति तले यानि सुखानि विद्यन्ते ये च भोगाः विद्यन्ते ते सर्वे अमी संसर्गजाः। अतएव संसर्गजसो भोगः कदाचित् आनन्दं न ददाति। एतत् आपातरमणीयं सुखं, किन्तु वस्तुतः ब्रह्म सकाशात् यदेवं सुखं प्राप्यते ब्रह्म सन्निधानेन सन्निकर्षेण सेवया संसर्गेण श्रवणेन मननेन ध्यानेन प्राप्त्या वा अकृतकारणेन वा अनुभूत्या वा
यत् सुखं प्राप्यते तत् सुखं नहीं तत् आनंद आनंदः एव तदेव तत्रैव उक्तं बाह्य स्पर्शे सशक्तात्मा बिंद त्यक्त्वा निज सुखं बाह्य स्पर्शेषु असक्त आत्मा आत्मनि जत सुखम बिंदति नाम प्राप्नोति स ब्रह्म जोग युक्त आत्मा सुखम अक्षयम अश्नुते तदेव ब्रह्म संस्पर्श जनितम सुखम तद भवति ब्रह्म जोगेन ब्रह्म परमात्मा संयोगेन तदेव सुखम लभ्यते अक्षयम सुखम तदेव अतएव परमार्थ सुखम अक्षयम अस्ति एतत् सुखम बहिः प्रतीयमानानि सुखानि आनंद इति यत् लौकिक भाषायाम् उच्यते एतत् बाह्य स्पर्श सशक्तात्मा एतत् किं न संस्पर्शज भोग एव एतत् आपातरमणीयम् अस्ति यही संस्पर्शज भोग दुःख यून एवते आद्यन्तवन्त कौन्तेय नते सुरमते बुध तद् वैपरीत्येन बाह्य स्पर्श सशक्तात्मा बिन्दत्यात्मनि च सुखं स ब्रह्म योगयुक्तात्मा सुखम् अक्षयम् अश्नुते अतएव भगवत संबंधिया यह यत् सुखम यह भोगः यह आनंदः सैव वास्तविकं सुखं ददाति वास्तवं सुखं भवति अतएव ब्रजे भगवन्तं श्रीकृष्णम् अङ्गीकृत्य उररीकृत्य ब्रजाङ्गनानां ब्रजवासिनां यत् सुखम् अस्ति एतत् सुखं पुनः किं भूतं सुखम् इति कथनेन एतत् वस्तुतः आनन्द पदवाच्यतम् अर्हति इदं सुखम् इति किमर्थं ब्रजगोपिकानां तु भगवता साकं कामसम्पर्कः अस्ति इति सामान्यजनाः वदन्ति अतएव तस्य तेषां सामान्यमतिनाम् इदं मतम् अपाकृत्य आचार्याः निगदन्ति प्रेमेर परमसार महाभाव जानी सेई महाभाव रूपा राधा ठाकुरानी गोप्यादेहे निज सुख वाञ्छा नास्तीत्यत्र किम्मानम् इति चेत् निजेन्द्रिय सुख कृष्णेन्द्रिय प्रतिवांछा धरे प्रेम नाम माने येन सुखेन येन भोगेन येन कार्येण भगवान प्रसन्नता भजते तदेव सुखम आत्मसुखम देहेन्द्रिय सुखम न भवति अतएव आत्मेन्द्रिय सुखम अतएव गोपीगणे गोपी गोप्यः भगवत् संबंधियं च सुखम् इच्छन्ति तदा भगवती एव सुखं ददति एव ताः भगवती सुख विधान पूर्वकं सुखं स्वीकुर्वते अतएव तासां तथाविध सुख लालसा नास्ति एव तत्र यदा भगवान् रात्रौ आत्मानं गोपायते तदा गोप्यः भगवतः अनुसरणं कृत्वा वदन्ति अनुसरणं कृत्वा विलपन्ति किं व्रजजनार्तिहन् वीरयोषितं निज जन स्मय ध्वंसन स्मित भज सखे भवत् किंकरी स्मनो जलरुहाननं चारु दर्शय ब्रजजनार्तिहन् ब्रजजनस्य आर्तिहरणकारी भवान् भवति पुनः हे वीर जोषितां निजजन स्मय ध्वंसन स्मित निजजनानां गर्भहरणकारी भवान् एव अस्ति अतएव किं कुरु न भज अस्मान् भजनं अस्मान् भजस्व किमात्मकं भजनं काङ्क्षते भोः ब्रजगोपिका न भज सखे भवत् किंकरी स्मनो जलरुहाननं चारु दर्शय चारु जलरुहाननं दर्शय एतत् चारु जलरुहानन प्रदर्शनमेव अस्माकं वस्तुतः सेवा वस्तुतः विशिष्टां कामपि सेवां गोपिका नापेक्ष्यते हे ब्रजजनार्तिहन् गोपीनाथ भवान् स्वकीयं चारु स्वरूपं प्रदर्शयतु जलरुहाननं प्रदर्शयतु तेनैव अस्माकं सेवा स्यात् इति वदति पुनः यत्ते सुजात चरण बुरुहं स्तनेषु पीतासने प्रियजन महि कर्कशेषु तेनाटवीमटसित व्यथते न किंचित् कूर्पादिभिः भ्रमति धि भवदायुषां न अस्यार्थ यत्ते सुजात चरणाम्बुरुहं हे भगवान
हे श्री कृष्ण, हे सख, भवतां सुजात चरणाम्बुरुहं पीतः शनै वयं कर्कशेषु स्तनेषु दधिमहि, कर्कशेषु वक्ष्येषु अस्माकं दधिमहि, धारयाम, केन शनैः धारयाम, भीतः धारयाम, किमर्थं न भवतः चरणकमलम् अतिसुकमलत्वात्, अस्माकं वक्षस्थल अतिकठिनत्वात् कदाचित् भवतः पीडा न भवेत् इति अस्माभिः भीता एव भवतः चरणकमलं कर्कशेषु वक्ष्येषु धार्यते। अतएव तत्र स्ववक्षकमले भव भगवतः चरणकमल धारणे अपि याः गोप्यः भीताः भवन्ति कदाचित् न कामयन्ति इति, कामयन्ति इति सत्यमेव वचनम्। अतएव श्री गोपिकानां सौभाग्यं प्रशस्य श्री भागवत कृतो अवादित्, नायं श्रियंगौ नितान्तरते प्रसाद स्वर्जोषितं नलिन गन्धरुचां कुतोऽन्या रासोत्सवेस्य भुजदण्ड गृहीत कण्ठ लब्धासि संयौदगात् ब्रजवल्लभीनां। हे अंगो, संबोधनं कुरुते अंग इति उद्धवं। नायं श्रियं, नायं न अयं प्रसादः केन लब्धः, नितान्तरतेः प्रसादः। अयं भगवतः नितान्तरतेः प्रसादः केनापि कयापि न लब्धः। श्रिया न लब्धो, भगवत्या लक्ष्म्यापि न लब्धः। तर्हि स्वर्जोषितं नलिनगन्ध रुचां कुतः, स्वर्जोषितां ये सुरवनिताः वर्तन्ते अप्सरसः, ताः कस्मात् लभन्ते, लक्ष्यन्ते, ताः अपि न कदाचित् लभन्ते। कुतः अन्या, यदा सुरवनिताः अपि न लभन्ते भगवतः नितान्तरतेः प्रसादः, स्त्री अपि भगवते लक्ष्मी अपि न लभते भगवतः नितान्तरतेः प्रसादः, तर्हि कः कुत्र अन्यः लभन्ते, न कदापि लभन्ते। तर्हि काः लभ्यन्ते, न रासोत्सवस्य भुजदण्ड गृहीत कण्ठ, रासोत्सव काले अस्य भगवतः श्रीकृष्णस्य भुजदण्डं गृहीत्वा कण्ठलग्नाः याः गोपिकाः ताः लब्धाशिषाः, ताः केन लब्धाशिषाः, भुजदण्ड गृहीत कण्ठ लब्धाशिषाः, तासां लब्धाशिषां भुजदण्ड गृहीत कण्ठ लब्धाशिषां ज उदगात्, यः प्रसादः उदगात् आविष्कृतः ब्रजसुन्दरीणां लब्धाशिषां भुजदण्ड गृहीत कण्ठ लब्धाशिषां भवतः ताः स एव प्रसादः लब्धः। अतएव सुखदेव प्रशंसां कुरुते। निवृत्ततर्ष सुखदेवः, निवृत्ततर्षः व्यासदेवः गोपिकानां भक्तिं, गोपिकानां प्रेमाणं, गोपिकानां भगवत रुचिं, भगवत अभिरुचिं रतिं कामं प्रशंसां कुरुते। अतएव यदि सामान्य कामपदवाच्यतां सैव भावः लभते, तर्हि तत्र निवृत्ततस्य आत्मारामः मुनयः तत्र मतिः न दद्युः कदाचित्। अतएव स मुनिभिः भगवत प्रेम ब्रजस्य यः स्वतंत्र प्रेम अस्ति, ज श्री राधा प्रभृतीनां ज श्री कृष्ण विषयिणी रति अस्ति, तत्सदैव प्रशस्या वर्तते। सम्प्रति पदस्य अर्थवो न राधसाध संस्थितौ इति धातोः राज्ञोति अभीष्टम् इति व्युत्पत्त्या अचि ततः स्त्रियां टापि अच प्रत्यय ततः टाप् प्रत्यय राध, तत्र टाप् प्रत्यय राधा इति पदं निष्पन्नं, यस्य अर्थः भवति सर्वकामदा। राध्नोति सकलान् कामान्, तस्मात् राधेति कीर्तिता सर्वान् अभीष्टान् पूरणं कुरुते। कस्य? मानवस्य तु पूरणं कुरुते इति सत्यं। भगवतः श्रीकृष्णस्य सर्वान् कामान् अभीष्टान् पूरयति सा राधा। अतएव श्रीकृष्ण वदति न प्रिये चारुशिले मुञ्चमयिमानमनिदानं सपदि विरहानले दहति मम मानसं देहि मुख कमलवधुपानमिति श्रीकृष्ण वदति। अतएव श्रीराधा अनया तत्रापि कथितं वदन्ति श्रीमद्भागवते श्रीराधा नास्ति इति। एतत् सत्यं। श्रीमद्भागवतस्य उत्पत्तिकालं कदा? यदा परीक्षिते ब्रह्मशापो जातः, सप्तधात्मके काले श्रीमद्भागवतं प्रकटितं जातं केन? सुखपरीक्षा संवाद माध्यमेन। अतएव
अपि काले श्री राधा तत्त्वं राधा रहस्यं प्रकटस्य विषयः न भवति इति कृत्वा सुखदेवेन तच्च गोपितम्, किन्तु व्याजेन एव उपलक्षणेन एव भगवत्याः श्रीराधायाः आदिन्याः श्रीकृष्ण स्वरूपस्य श्रीकृष्णस्य अभिन्न स्वरूपायाः नाम एव स्वीकृतं किल। किमर्थं सुखदेव श्रीराधायाः नाम न स्वीकृत इत्यत्र गर्गसंहितायां विद्यते। श्रीराधा नामोच्चारणेन मूर्च्छा षाण्मासिकी भवेत्। कदाचित् सुखदेवः यदि श्रीराधायाः भगवत्याः प्रेमवत्याः महाभावस्वरूपिण्याः नाम ग्रहणं कुरुते गृणते तदा तस्य षाण्मासिकी मूर्च्छा भवति। अतएव यदि षाण्मासिकी मूर्च्छा कदाचित् भवेत् तर्हि श्रीमद्भागवत साप्ताहिकं भागवतं कथं प्रकटितं भवेत् भो। अतएव सप्ताहावधिकाले श्रीमत्याः श्रीराधारण्याः नाम सुखदेवेन न गृहीतम् इति सत्यं, किन्तु व्याजेन गृहीतं। तत्र विरह महाविरह काले यदा गोप्यः वनपति गच्छन्त्यः विद्यन्ते, यदा हे कृष्ण कुत्र भवान् इति अनुसरणं कृत्वा दृष्टव कच्चित् दस्वथ प्रख्य निर्गधनमन नन्द सोनु गत हृत्वा प्रेमहासावलोकने कच्चित् पुरवकाशोक नाग पुन्नाग चम्पका इत्यादि रोदनं कृत्वा विलाप पुरसरः यदा गच्छन्त्यः विद्यन्ते गोपवनिताः श्रीकृष्ण प्राण सख्यः, तदा किं भवति? तदा कदाचित् श्री राधिकया साकं श्री नन्दनन्दनस्य चरणकमल चिह्नम् आविष्कृत्य धन्यः बभूवुः। तदा गोप्यः वदन्ति अनया राधिता नूनं भगवान् हरिरीश्वर यन्न विहाय गोविन्द प्रीत यामनयतः अनया आराधितः यया राध्यते गोविन्दः यया राध्यते अयं राधा इति। अनया राधितो नूनं भगवान् हरि ईश्वर यत् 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 माने यस्मात् न विहाय अस्मान् विहाय गोविन्दः प्रीतः यां रह अनयत, रह रात्रौ यां गोपिकां राधिकां अनयत स्वीकृत्य पुत्रापि छन्नः वनतरुलता कुञ्जतं गहने कदाचित् गुप्तः रहलीला साधयितुं कदाचित् आत्मानं गोपयति। अतएव अनया राधित नूनं भगवान् हरिरीश्वर यन्न विहाय गोविन्द प्रीत यामनयतरः इति गोप्यः उच्चारयन्ति। एवं व्याजेन श्री राधिकायाः नाम श्रीमद् उच्चारितं किल। किञ्च श्रीमद्भागवते पुनः तत्र मंगलाचरणे द्वितीय स्कंदे सुखदेवः यदा मंगलाचरणं कुरुते, प्रथमे स्कंदे मंगलाचरणं व्यासः कुरुते, द्वितीय स्कंदे मंगलाचरणं सुखदेवः कुरुते, परीक्षिते यदा प्रारम्भं कुरुते श्रीमद्भागवतं प्रारम्भं कुरुते तदा तदा अयमेव श्लोकः, इदमेव पद्यम्। नमो नमस्ते श्रुसभाय सात्वतं विदूर काष्ठाय मुहुकुयोगिनाम् निरस्त साम्यातिशयेन राधसा स्वधामनि ब्रह्मणि रंस्यते नमः, स्वधामनि ब्रह्मणे रंस्यते नमः। चतुर्थ्यन्त नमः नमस्ते ऋषभाय, ऋषभाय नाम यः ऋषभः विद्यते, यः सौण्डः विद्यते, कुशलः विद्यते, सात्वतां कुशलः, तस्मै नमः। नमो नमस्ते ऋषभाय सात्वतां विदूर काष्ठाय मुहुकुयोगिनां, यः कीदृशः पुनः तस्मै न कुयोगिनां विदूर काष्ठाय, विदूर काष्ठाय नाम विदूर विशेषेण दूर, विदूर विशेष भावेन दूर, काष्ठ दिक् यस्य विदूर काष्ठाय कुयोगिनां कृते यस्य दिक् दूरे विद्यते अतिशयेन दूरं भवति विदूर काष्ठाय मुहुकुयोगिनां, कुयोगिनां कुयोगी इति कथनेन ये च भगवत निष्ठाः न भवन्ति आरुह्य कृच्छ्रेण परम पदम ततः पतन्त्यधनादृत जुष्पदङ्घ्रय भगवत् चरण अनासक्त शून्य योगिनः बौधादयः एते कुयोगिनः एतेषां नमो नमस्तु ऋषभाय सात्वतां विदूर काष्ठाय मुहुकुयोगिनां निरस्त साम्यातिशयेन राधसा। केन केन रंस्यते न निरस्त साम्यातिशयेन राधसा। राधा नाम तेजः, राधसा तेज, तेजसा साकं तेजसा साकं निरस्त साम्यातिशय तेजसा, तस्य माने साम्यातिशय माने न तस् समस्या विधिको कुतन्य तस्य समानः कश्चन नास्ति, ततोपि अधिकः कश्चन नास्ति। निरस्तः साम्यातिशय जस्य
तथाभूतं तेज तेथाभूतं तेजसा स्वधामनि निज धामनि ब्रह्मधामनि स्वधामनि ब्रह्मणि रंस्यते तस्मिन् नम। अत्र यद्यपि तेज पदवाच्य राधसा इति कथनेन तेजः वाच्यं भवति, तथापि अत्र राधसा इति कथनेन स्वामिनी वृषभानु नन्दिनी एव व्याजेन उपलक्षिता वर्तते। नमो नमस्ते वृषभाय सत्वतां विदूर काष्ठाय मुहुकुयोगिनाम् निरस्त साम्यातिशयेन राधसा स्वधामनि ब्रह्मणि रंस्यते नम। एवं तर्हि पंचवादन मध्ये अस्माभिः समाप्यमिति झटित्येव गच्छामः। तर्हि एक एव तर्हि चलतु चलतु 10 निमेषावधि अस्ति 5-10। तर्हि एतादृशम् अमृतं कुतः प्राप्नुमः भो? चलतु सारयन्तु सारयन्तु अग्रे सारयन्तु। अग्रे गच्छामः, चलामः, धावमानां सन्ति गच्छामि। तत्र किमस्ति न तर्हि तेजशब्देन राधा उच्यते इत्यत्र किं प्रमाणं तत्रापि अस्ति? समोनतन्त्रे एकैव भवेत् तेज राधा माधव नाम दृक्। पुनः गौरतेज विनाजस्तु श्याम तेज समर्चय जपेद् वा ध्यायते वापि स भवेत् पातकी शिवे। हे शिवे, महादेवः वदति, हे शिवे, गौर तेज विना माने श्री राधा तत्व विना श्याम तेज जह समर्चयेत अथवा जपेत सह पातकी भवेत्। तथा श्री राधां परित्यज्य एकं श्री कृष्णं जह भजनं कुरुते अर्थात श्री राधा भगवतीं परिपूर्ण अभिन्न स्वरूपं राधदायिनीं भगवतः अभिन्न स्वरूपं प्रेम स्वरूपिणी महारागमयीं श्री राधां यह न जानाति अयं पातकी भवति इत्यर्थः। अतएव श्री राधा प्रेमणः सर्वाधिक्यं तत्र सर्वत्र वेदे अपि पुनः पुराणे अपि पुनः श्रीमद्भागवते अपि पुनः गर्गसंहितायाम् अपि पुनः वैष्णवशास्त्रेषु अपि पुनः चतुसम्प्रदायेषु वैष्णवेषु अपि सर्वत्र निगदितम् अस्ति। यदि श्री राधा प्रेम्णः तादृशं महात्म्यं न स्यात् तो निवृत्त तरसः निर्धूत कसायः शुकदेवः कदाचित् पुनः पितुः समीपे श्री प्रास पंचाध्यायं श्री राधिकया साकं श्री गोपाल गणाभिः साकं ब्रज रस रसिकस्य श्रीकृष्णस्य यः कामरसः नहि कामरसः यः उज्ज्वलरसः यः नहि शृङ्गाररसः अयं वैष्णवी तु अयम् उज्ज्वलरसत्वेन उच्यते। अयम् उज्ज्वलरसस्य कथनं न कदाचित् सुखदेव शृणुयात्। अतएव यदि तादृशः कश्चन निर्धूतकसायः महामुनि अपि श्री राधिकायाः श्री गोपाङ्गना ब्रजेन्द्र नन्दनस्य रसगाथं शृणोति रसगाथं श्रुत्वा आप्लुतः भवति षाण्मासिके मूर्च्छां भजते। तर्हि कोनो खलु कथा कामस्य तत्र का कथा कामस्य का कथा तत्र सामान्य जनानां पामराणां या कथा रास इति कथनेन पामराः यथा अधिगच्छन्ति श्री राधिकाया नाम्ना ग्रहणे या लोकेषु यथा भिन्न प्रचारं कुरुते का कथा भो विद्वांसः तत्र का कथा विद्वत् तल्लजा एव तत्र निर्धूत कसायः परमहंसः एव तत्र जानन्ति श्री राधिकया साकं श्री नन्दनन्दनस्य सहस्रारपीठे परब्रह्मणः जा केली भवति जा लीला भवति जा सहस्रारपीठीय भौमलीला एषा काचित् भवति। अतएव सहस्रारपीठे सर्वत्र परादेवतायाः स्वकीय प्रियाः साकं लीला भवति। अतएव पार्वती सहित अर्बुद नारीद्वया संकर्षण क्रीडा मदमत्तया यदा सहस्रारपीठे श्री महेश्वरः रमते तदा सहस्रासु पार्वत्या साकं सहस्रासु नारीषु रमते। एवं संकर्षणोऽपि एवं भगवान श्रीरामोऽपि एवं श्री नन्दनन्दन श्रीकृष्णोऽपि सहस्रारपीठे प्रियाभिः साकं प्रेमोन्मत्तस्य भगवतः परं ब्रह्मणः लीला एव गीयमानः विद्यते। अतएव सहस्रारपीठीय लीलायाः भौमावतरणं यदा भवति तदा सामान्य जन जुगुप्सते विद्वांसः न जुगुप्सते इत्यर्थः। तर्हि अतएव सुखदेवः गायति आनन्दं गायति। किं गायति?
श्री राधिका साकं श्रीकृष्णस्य लीलां पुरस्कृत्य श्री सुखदेवः गायति विक्रीडितं ब्रजवधूभिरिदं च विष्णो श्रद्धानुतोनु शृणुयादथ वर्णयेज्ज भक्तिं परां भगवती प्रतिलभ्य कामं रुद्रोगमस्व पहिनोत्यचिरेण धीर विक्रीडितं क्रीडा भगवता साकं ब्रजवधूनां या क्रीडा श्री राधा ललितादीनां या क्रीडा विक्रीडितं ब्रजवधूभिः इदं विष्णुः जा क्रीडा विक्रीडितं ब्रजवधूभिरिदं च विष्णु श्रद्धान्वितः अनुशृणुयात् जः जः शृणुयात् किं भवति श्रद्धान्वितो अनुशृणुयात् अथ वर्णयज्ज किं भवति भक्तिं परां भगवती भगवती परां भक्तिं संलभ्य भक्तिं परां भगवती प्रतिलभ्य पुनः किं भवति कामं प्रहिणोति जो काम हृद्रोग जस्य नामान्तरं भवति हृद्रोग इति तस्य हृद्रोगस्य कामस्य निरसनं कुरुते प्रहाणं कुरुते अतएव हृद्रोगस्य विनाशनं भवति भगवतः स्वप्रियाभिः साकं नित्यलीला श्रवणेन श्री महारास लीला श्रवणेन श्री राधा ललितादीनां दिव्यलीला उज्ज्वललीला श्रवणेन कामस्य विनाशः भवति भगवतः कलङ्क श्रवणेन स्यमन्तकमणिहरण इत्यादि कलङ्क श्रवणेन भगवतः कलङ्कापनोदनं भवति भगवतः यदा कदाचित् भाद्रमासि चतुर्थी तिथौ यदि कश्चन चंद्र दर्शनं कुरुते तद् स्यमन्तकलीलावतरणं पठति अतएव कलङ्कहरणं तेन भवति भगवतः वनवासलीलां यः पठति शृणोति माने वर्णनं वा कुरुते अस्य राज्यपदलाभः भवति अस्य राजश्री लभ्यते तेन अतएव भगवतः तथा एव भगवतः प्रिय रामाणां श्री राधा ललितादीनां सुखम आनंदम ब्रह्म सुखम ब्रह्मणः जयत सुखम आनंद विधानम रासलीलां स्मृते तस्य काम विनाशनम अनायासं भवति इत्यर्थः अतएव एष यदि कामलीलाः स्यात् तर्हि अनेन काम विनाशः न कदाचित् भवेत् एवं तत्र अतएव श्रीशुक उद्धवोऽपि ज्ञानं लब्धं गोपाङ्गनाभिः साकं तत्र उद्धवेन अस्माकं तत्र ओडिया काव्ये अपि जस्ति ज्ञानभाण्डे दधि देले नाश जाए सेहु भले ज्ञान कथा किं पाहि कहिलहे हरिदूत इत्यादि तत्र एवं गोपाङ्गनाभिः साकं यदा उद्धवस्य वस्तुतः ब्रह्मज्ञानं जातं यदा प्रेम्णः वास्तवं स्वरूपम् उद्धवेन आविष्कृतं तदा उद्धवः वन्दे नन्द ब्रजस्त्रीणां पादरेणुम् अभिक्नस यासां हरि कथोद्गीतं पुनःति भुवनत्रयम् इति पौनपुण्येन उच्चारणपूर्वकं गोपाङ्गनानां चरणकमलेषु प्रणामः कुरुते अयम् उद्धवः पुनः उद्धवः साश्रुलोचनेन किं वदति श्रीकृष्णाय निवेदयति किं न वदति आसामहो चरणरेणु जुसामहं स्याम भगवान् वदति उद्धव किम् इच्छति न इच्छामि किमिति उद्धव वदति आसामहो चरणरेणु जुसामहं स्याम वृन्दावने किमपि गुल्म लतौषधीनां यादोस्त्यजं स्वजनमार्य पथं च हित्वा भेजुर्मुकुन्द पदवीं श्रुतिभिः विमुर्ग्यां मुकुन्द पदवीं भेजु काः गोपिकाः किं त्यक्त्वा आर्यपथं स्वजनम् आर्यपथं त्यक्त्वा कश्चन साधकः सर्वं किमपि त्यक्तुम् उच्छहते स्वजनं न त्यक्तुम् उच्छहते आर्यपथं तु न कदाचित् त्यजति जसकाम व्यक्ति भवति साधकः अतएव न कदाचित् आत्मना कीर्तिं दत्ताञ्जलिं भवति किन्तु एताः ब्रजगोपिकाः आर्यपथं स्वपतीन् स्वपुत्रान् स्वगृहान् सर्पगृहाणि सर्पं किमपि त्यक्त्वा गोविन्दे दत्तमानसाः अतएव ताः भेजुर्मुकुन्द पदवीं श्रुतिभिः विमुर्ग्य जा गोविन्द पदवी गोविन्दस्य चरणकमल पदवी विद्यते सा पदवी ताभिः प्राप्ता
केन आर्यपथं त्यक्त्वा पुनः स्वजनं त्यक्त्वा। तर्हि भवान् किम् इच्छति उद्धव? न आसां ब्रजवनितानां चरणकमल जुषां वनस्पतीनां मध्ये एकः स्याम्। वृन्दावने याः वनस्पतयः सन्ति, याः तृणलताराजिना पङ्क्तयः सन्ति, तासु तृणलता पङ्क्तिषु अहम् एकः स्याम्। कथं ताः ब्रजवनिताः यदा कृष्णान्वेषणपूर्वकं कृष्णे दत्तमानसाः गमिष्यन्ति किल, तदा तासां चरणरेणुः मया प्राप्स्यते कदाचित् इति धिया आसामहो चरणरेणुजुषामहं स्याम्। वृन्दावने किमपि गुल्मलतौषधीनां यादुस्त्यजं स्वजनमार्ज्य पथं च हित्वा भेजुर्मुकुन्द पदवीं श्रुतिभिः विमुर्ग्यां। भेजुर्मुकुन्द पदवीं श्रुतिभिः विमुर्ग्यां। तथा भूता अस्माकं श्रीराधा समेता ब्रजगोपिका तासाम् अपि तत्र केवलं श्रीमद्भागवते श्रीराधिकाया गोप सुन्दरिणां वर्णनम् अस्ति, अपि तु उपनिषत्सु अपि तत्र उपनिषद् राधिका उपनिषत् इति उपनिषत् अष्टोत्तरशत उपनिषदः विद्यन्ते। तासु प्रायः सामान्य संख्या इदानीम् उपलभ्यते, तस्य संख्या 11 संख्या वा। तासु नैकाः संख्याः उपनिषदाः। तत्र राधिका उपनिषद् इति काचित् उपनिषद् अस्ति, राधातापने उपनिषद् अपि अस्ति। तत्र राधिका उपनिषदि श्रीराधा वेदधात्री इति, सर्व विद्या इति, सर्वाद्या इति, विश्वजननी इति, जगतपाविनी इति, मूलप्रकृति इति, गान्धर्व इति, क्षेत्रज्ञ शक्ति इति, क्रिया शक्ति इति, लीला शक्ति इति, जगज्जन्मादि कारण स्वरूपा इति इत्यादि रूपेण वर्णिता वर्तते। राधा तापन्यामपि श्रीराधा लोकमाता लोकवासिनी इत्यादि नाम्ना उच्चार्यते। अतएव तत्र राधा तापन श्रीराधा लोकमाता लोकवासिनी लोकजननी गोलोकजननी इत्यादि नाम्ना ख्यापिता वर्तते। तत्रापि कदाचित् पुराणेषु अपि सर्वत्र श्रीराधिकायाः नाम श्रूयते। श्रीराधा भगवतः प्राणप्रिया प्राणवल्लभा रूपेण माने स्वरूप श्रीकृष्णस्य सकाशात् अभिन्न तनुरूपेण श्रूयते। तत्र पुरा वृन्दावने रम्ये गोलोके रासमण्डले सतशृङ्गे कलेशे च मालती मल्लिकावने रत्नसिंहासने रम्ये तस्थौ तत्र जगत्पति शिक्षामयश्च भगवान् बहुव रमणोच्छुक शिक्षामय भगवान् रमणोच्छुक सञ्जातः। एतस्मिन् अन्तरे दुर्गे महादेव वदति भगवती एतस्मिन् अन्तरे दुर्गे द्विधा रूप बभूवस दक्षिणाङ्गं च श्रीकृष्ण वामाङ्गं च श्रीराधिका। एवमेव श्रीकृष्णः तनुद्वयं स्वीकृत्य आत्मानम् आनन्दं ददाति। एवं स्कंद पुराणे अपि भगवतः आत्माराम संज्ञां पुरस्कृत्य इदं वचनम् आविष्कृतम्। भगवान आत्माराम गणाकर्षि आत्मारामाणां मुनीनां निर्ग्रन्थापिरुक्रमे कुर्वन्त्यहेतु किं रतिम् इत्थं भूतगुणः हरिः इत्थं भूतगुणः भवति तेन आत्मारामः आकर्षितः सन्ति। न केवलं मुनयः आत्मारामः अपि तु आत्माराम शिरोमणि स्वयं भगवान् भवति। भगवान् परब्रह्म परमात्मा भवति। अतएव आत्माराम इति तस्य किंभूत कथम एषा संज्ञा इति तत्र स्कन्दपुराणे उच्यते। आत्मा तु राधिका तस्य तया एव रमणा दशो आत्मारामतया प्राज्ञै प्रोच्यते गूढवेदिभिः ज्ञानिभिः प्रेक्षावद्भिः। राधिकया रममाणस्य श्रीकृष्णस्य आत्माराम संज्ञा सफलीकृता इति उक्तम्। आत्माराम तया प्राज्ञै उक्तं गूढवेदिभिः। एवं वराहे पुराणे अपि तत्र राधा संक्षेपेण गच्छामि। तत्र राधा समाश्लिष्य कृष्णम् अक्लिष्टकारिणं स्वनाम्ना विदितं कुण्डं कृतं तीर्थं कुण्डमिति ख्यातः सर्वपापहरं शुभं। तत्र कदाचित् वृषभासुर अरिष्टासुर इति कश्चन असुरः आसीत्। तस्य असुरस्य निधनं भगवता श्रीकृष्णेन अकारि।
असुर निधनानन्तरं भगवती राधा परिहासेन प्रभृति भवता असुर गोवधं कृतमिति कृत्वा नाहं भगवतः अङ्गस्पर्शं करिष्यामि इति भगवान् वदति किं तर्हि वयं करणीयं प्रायश्चितमहं कर्तुं प्रभवामि। तर्हि भगवती श्रीराधा वदति सर्पतीर्थ स्नानं कृत्वा मां प्रति आगच्छतु। तदा भगवान् श्रीकृष्ण सर्वतीर्थानाम् आवाहनं कृत्वा एवं कुण्डं संस्थापयति। एतत् कुण्डं भवति श्यामकुण्डम् इदानीमपि वृन्दावने विराजमानं विद्यते। श्री श्यामकुण्डं जयतु। श्री राधिकापि सर्वे तीर्थ श्यामकुण्डे निवसन्ति। अत एव श्री श्यामसुन्दरस्य बहु कीर्तिः भवति इति कृत्वा सख्यः वदति, हे राधे भवत्याः अपि एकं कुण्डं स्थापनं भवेत्। अतएव एका प्रणाली निर्मिता भवति। श्यामकुण्डतः जलम् आनीय राधाकुण्डस्य संस्थापनमपि क्रियते। एवं राधाकुण्ड श्यामकुण्डयोः इतिहासः अस्ति वृन्दावने भूमि। अत्र वराहपुराणे कथनमस्ति श्री राधाकुण्ड श्यामकुण्डयोः आविष्करणं भवति। एवं तत्र राधा श्री भगवतः अङ्गस्पर्शं कृत्वा सानन्दं सुखं ददाति श्रीकृष्णाय। तत्र राधा समाश्लिष्य कृष्णम् अक्लिष्टकारिणं स्वनाम्ना विहितं कुण्डं कृतं तीर्थम् अदूरत राधा कुण्डमिति ख्यातं सर्वपापहरं शुभमिति। एवमपि वायुपुराणे राधा विलास रसिकं कृष्णाख्यं पुरुषं परं श्रुतवानस्मि वेदेभ्य जातस्तद गोचर भवेत्। एवं वायुपुराणे अपि श्री राधा विलास रसिकः श्रीकृष्णः परम पुरुषः भवति श्री राधा संसर्गेण इति उक्तं। नारद पञ्चरात्रमपि अस्माकं वैष्णवानां पञ्चरात्र आगमिनां परमोपास्यं शास्त्रम् अस्ति। तत्रापि अपूर्वं राधिकाख्यानं गोपनीयं सुदुर्लभं सद्य मुक्तिप्रदं शुद्धं वेदसारं सुपुण्यदम् इति अपूर्वं राधिकाख्यानं श्री राधिकायाः आख्यानम् अति गोपनीयं सुदुर्लभं सुखकरं सद्य मुक्तिप्रदं वेदसारम् इति निगदितम् अस्ति। एकमेकं श्लोकम् उक्त अग्रे गच्छामि। अस्माकं रसरसिक परम रसरसिक श्री जीवगोस्वामी दार्शनिक चूड़ामणि अपि जीवगोस्वामी वदति अखिल रसामृत सिन्धो सान्द्रानन्द चमत्कारिणः श्रीकृष्णस्य श्री राधायाः संयोगेन रसः प्रवर्धते आनन्दस्य विवर्धते। नाम आनन्द सिन्धो श्रीकृष्णस्य पुनः आनन्दस्य विवर्धनं कोऽयं कुरुते वा केयं कुरुते वा इयं श्री राधिका एव कुरुते। अखिल रसामृत सिन्धो अपि आनंद विवर्धनम् अखिल रसामृत सिन्धो रस विवर्धनम् अखिल आनंद सिन्धो आनंद विवर्धनम्। अतएव तत्रैव उक्तमस्ति श्री राधा संयोगेन एव अस्य मदन मोहन संज्ञा श्री राधिकया यदा श्रीकृष्णः संयुक्तः भवति तदा मदन मोहन भवति। अन्यथा अयं स्वयं मदन मोहित भवति अयं श्री राधिका विना। राधा संगे यदा भाति तदा मदन मोहन अन्यथा विश्व मोहोपि स्वयं मदन मोहित इति। तस्मात् श्री राधा माधव मिलित वपुर्त्वात् श्री जगन्नाथ मदन मोहन एव अस्य देवस्य विजय स्वरूपः उत्सव स्वरूपः मदन मोहनः विद्यते। अतएव वस्तुतः अयं श्री राधिकया संयुक्तः एव। अतएव गौरवपुः अस्य वपुः भवति गौरः पुनः अस्य श्रीमुखं भवति कृष्णवर्णम्। अतएव राधालिङ्गितम् इति स्पष्टमेव प्रतीयते इति वैष्णवानां राधान्तः। श्रीक्षेत्रे यदा भगवान् श्रीकृष्णः द्वारपत्यां रुक्मिण्यादिभिः स्वकीय प्रियाभिः तिष्ठति तदा अयं पूर्ण परब्रह्म। यदा मथुरायां तदा लोकलीलायाम् आधिक्येन यदा ब्रह्म लोकलीलां कुरुते तदा च आधिक्यं विद्यते। अतएव अयं पूर्णतरः। यदा ब्रजभूमि यदा ब्रजेन्द्रनन्दनस्य अङ्गनक्रीडादिकं रचति अथवा कुञ्जालये सुप्रियाभिः कुञ्जलीला रहलीलादिकं प्रस्तुतं कुरुते तदा अयं पूर्णतमः विद्यते। श्रीक्षेत्रे तु कलावस्मिन् युगे श्री राधा माधवयोः एकरूपत्वात् अस्माकं प्राणनाथः जगन्नाथः परिपूर्णतमः विद्यते इति सत्य। तस्मात् गायति श्री शङ्करः रसानन्दो राधा सरसवपुरालिङ्गन सुख
अतएव राधा पूर्ण शक्ति कृष्ण पूर्ण शक्तिमान दुई वस्तु भेद नहीं शास्त्र परिमाण मृगम दत्तान गंध जैसे अभिछेद अग्नि ज्वालाते जैसे नहीं कबू वेद राधा कृष्ण तैसे सदा एक स्वरूप लीला रूप आस्वादिते धरे दुई रूप एवं कवि कर्णपुर भी कवि कर्णपुर श्लेषे न बदते पण मधुरे बहु मधुरया गिरा वदति प्रियानते हम कृष्ण वदति श्री राधा राधिकायै कश्चन वदति त्वम् अहं तव प्रिय इति एतत् केवलम् अहं त्वं मम प्रिय इति अयं प्रवादः कश्चित् वदति त्वं मे प्राण इति अयं प्रलापः कश्चित् वदति त्वमेव मम अहमेव तव इदमपि तुच्छं तर्हि सत्यं किमिति युष्मदस्मत् कश्चन प्रत्ययः नास्ति वस्तुतः एकरूपम् अस्ति अस्माकम् आवयुः इति श्रीकृष्ण वदति कवि कर्णपुर मुखेन कवि कर्णपुर श्रीकृष्ण मुखेन वदति प्रियनतेऽहं त्वमपि च मम प्रेयसीति प्रवाद त्वं मे प्राणा अहमपि तव स्मृति हन्त प्रलाप त्वं मे तस्मात् त्वं मे ते स्यात् अहमपि तच्च तच्च नो साधु राधे व्याहारो नो नहि समुचित जुस्मदस्मत् प्रयोग व्याहारो नौ नहि समुचित जुस्मदस्मत् प्रयोग एवं एवं मयट देवी कृष्णमयी प्रोक्ता राधिका परा देवता कृष्णमयी इति कथनस्य टीकाकारे बहुला चर्चा कृता तदं नाम वच्मि तर्हि मयट पदस्य विकारत्वेन अवयवत्वेन व्याप्तित्वेन संसर्गत्वेन अनेकार्थः तत्र विकारत्वेन अपि राधिका अवयवत्वेन अपि राधिका व्याप्तित्वेन अपि माने प्राचुर्यत्वेन अपि राधिका पुनः श्रीकृष्ण संसर्गत्वेन अपि राधिका एव कृष्णमयी भवति कृष्णमयी कृष्णजार अंतरे बाहिरे जहाँ जहाँ नेत्र पड़े तहाँ कृष्ण स्फुरे गौतमी अतंत्र देवी कृष्ण कृष्णमयी प्रोक्त राधिका परा देवता सर्वलक्ष्मीमयी सर्वकांति समयिनी परा देवी भवति कृष्णमयी भवति राधिका पुनः परा देवता भवति इत्यादि समेषां पदानाम् अर्थः बाहुल्येन प्रयुक्तः न वच्मि पुनः तत्र परा किमर्थं न जगतमोहन कृष्ण ताहर मोहिनी अतएव समस्तेर परा ठाकुराणी जगतमोहन कृष्ण भवति जगतमोहन तमपि कृष्णं मोहयति इति कृत्वा सा परा देवता अस्ति एवं श्री जगन्नाथ चेतनायं इत्यत्र बहुलः विशालः विषय संक्षेपेण वाक्यद्वयेन मया उच्यते तत्र कविः जयदेवः स्वकीये काव्ये गीत गोविन्दम् इति प्रसिद्धे काव्ये सर्वत्र श्री राधा महत्तम राधा कृष्णयोः महत्तम श्री राधा कृष्ण केलि जयंती जमुना कूले रह केलय इत्यादीनां केलि रहस्यं प्रतिपाद्य श्री राधा कृष्ण लीला वैचित्र्यं संपूर्णं श्री जगन्नाथ एव आरोपितो भवति इति वदति अतएव श्री जगन्नाथस्य कृते गीत गोविन्दं समर्पयति प्रिय चारुशिले मुञ्चमयिमानमनिदानम् इत्यादि इत्यादि द्वारा श्री राधिकायाः वशवर्ती भवति श्री कृष्णः इति तत्र अभिरुचिं प्रपुष्णाति पुनः स्मरगरल खण्डनं मम शिरसि मण्डनं देहि पद पल्लवमुदारम् इत्यादि विश्व प्रसिद्ध पद्यानाम् इदमेव अवतारणं जत श्री राधा सत्याः राधा सत्य समर्पित वस्तु एव श्रीकृष्णमस्ति श्रीकृष्ण परब्रह्म अस्ति तमेव श्रीकृष्णाख्य परब्रह्म तदेव श्रीकृष्णाख्य परब्रह्म अस्माकं लीलाचलनाथ इन्द्रनीलमणिमस्ति नान्यः इत्यत्र श्री जगन्नाथ तत्रापि अस्माकं वैष्णव परम्परायां गौडीय वैष्णवाः यथा श्री राधा शक्तिं सातिशयेन आधिक्यं ददति तथा अस्माकं उत्कल परम्परायामपि श्री जगन्नाथदासः शैव राम भागवत रासकेली गुंडीचा भागवत इत्यादि नैक ग्रंथ विरचितवान् तत्र शैव राम भागवते राधा कृष्ण विवाह इत्यादिकं सर्वं तत्र प्रकटितम् अस्ति श्री राधा कृष्णयोः बाल्यकाले कथं विवाह संजात इत्यादि यशवन्तदास तत्र प्रेम षोडशी मंत्रस्य अधिदेवता श्री राधा इति अभिप्रायं पोषयति तत्र नीलाचलनाथ विग्रह द्वयस्य श्री राधा कृष्णयोः मिलिततनु इति
जसवन्तदासस्य अभिप्राय अच्युतानन्ददासः रसाम्बुदसिन्धौ सहस्रारपीठे सहस्रप्रियासु सहस्रयोगिषु माने सहस्रगोपीषु श्रीकृष्ण जोगिरूपाणां सहस्रगोपीषु श्रीराधाकृष्णयोः लीला प्रवहन्ति विराजते इति सम्पूर्णं वर्णनं कुरुते। तत्र शिशु अनन्तदासोऽपि हेतुदय भागवते श्रीकृष्ण अनादि श्रीराधा तस्य आदिरूपा इत्यादि रूपेण वर्णनं कुरुते। श्रीचैतन्यदेवः अस्माकम् आश्रित्य वा पादरतां पिनष्टो वा मद्दर्शनात् मर्मः तां करोतु वा यथा तथा वा विदधातु लम्पट मत्प्राणनाथस्तु स एव नापरः इत्यादि विलाप माध्यमेन आत्मानं राधा भावेन विचिन्त्य आत्मानं राधा भावेन संस्थाप्य दिव्यां गौडीय वैष्णव धारां प्रकटीकुरुते इति संक्षेपेण ब्रवीमि। तत्र निम्बार्क वल्लवादि परम्परायां सर्वेश्वरित्वेन अस्माकं श्रीराधा संस्तुता पूजिता अर्चिता च विद्यते। श्री वेदांत कामधेनु ग्रंथे निम्बार्क आदि प्रथमं श्लोकं लिखति अंगे तु वामे वृषभानुजाङ्मुदा विराजमान मनुरूप सौभगम् सखी सहस्रे परिसेवितां सदा स्मरेम देवीं सकलेष्टकामुदाम् इत्यादि तत्र बहुला चर्चा विद्यते। सामान्यम् एकं श्लोकं तत्र उद्गीतं तत्र सखी समन्विता भगवती वृषभानुजा श्रीराधा संसेव्यमाना विद्यते समर्चिता विद्यते इति स्वामिन्यष्टके वल्लभ संप्रदाय स्वामिन्यष्टकं प्रसिद्धमस्ति। तत्रापि श्रीराधायाः परा स्वामित्वेन परा देवतात्वेन कीर्तनम् उत्कलय साहित्ये दीनकृष्णदासेन गोपालकृष्णेन कविसूर्यबलदेवेन अभिमन्यु सामंत सिंगारेण वनमालीदासेन उपेन्द्रभंगेन एतैः महाकविभिः सर्वत्र राधाकृष्ण गीता राधाकृष्ण लीला गानेन एते सर्वे अपि प्रमुखाः तत्र मुखरिताः वर्तन्ते इत्यत्रातिशयोक्ति नास्ति। एवं वंगीय कविषु अपि विद्यापतिः चण्डीदास नरोत्तम ठाकुर गोविन्ददास ज्ञानदास जदुनन्दनदास प्रमुखाः पुरन्दराः कुशलिनाः कवयः विद्यन्ते। एवं पौर्णमास्याः एकाम् उक्तिम् उक्त्वा मदीयां वाचं तत्र संघटयामि। श्री भगवतः श्रीकृष्णस्य नन्दनन्दनस्य यः प्रेमा भवति तस्यैव प्रेमा किमात्मक भवति तेन किं भवति का प्रतीतिः भवति वृषभानुजायाः का प्रतीतिः भवति भगवत्याः श्रीराधाः परा भक्तिपरायणायाः अस्माकं स्वामिन्या इति पौर्णमासी काचित् ऋषि नारी प्रतिमा नारी नान्दिमुखीं स्वशिष्यां प्रति ललित माधवे विरद्ध माधवे ग्रन्थे अवादि मुख्यं पीडाभिनवकालकूटकटुता या पीडा भवति न भगवतनन्दनन्दनस्य जः स्निहति तस्य पीडा जा भवति ता पीडा कीदृशी कालकूटकटुतामपि न्यूनीकरोति। कालकूटहालाहल विषस्य जा कुटता तामपि दुःख माने दुःखदायिकता न्यूनीकरोति। पीडाभिनवकालकूटकटुता गर्भस्य निर्वासनो निस्यन्देन मुदां सुधा मधुरिमा हंकार संकोचन सुखम किमत्वं न निस्यन्देन मुदा सुधा मधुरिमा सुधायाः यः मधुरिमा तस्य मधुरिम्नः निस्यन्दन तस्य निस्यन्दनस्य यः प्रतीतिः तस्याः प्रतीतिः संकोचनं भवति। अमृतादपि अमृतस्य अपि संकोचनं भवति तादृशं किमपि तत्र सुखं भवति। पीडाभिनवकालकूटकटुता गर्भस्य निर्वासनं निस्यन्देन मुदा सुधा मधुरिमा संकार संकोचन प्रेमा सुंदरी हे सुंदरी प्रेमा क्या भवति प्रेमा सुंदरी नंद नंदन करो जागर्ति जस्यन्तरे किं भवति न ज्ञायन्ते स्फुटमस्य वक्रमधुरा स्तेनैव विक्रान्तय कः विक्रान्तय भवन्ति तेनैव ज्ञातः स एव जानाति का प्रतीतिः भवति कालकुटतां कालकुटविषस्य हालाहल
कुटतां न्यूनीकृत्य अधिका पीडा भवति। सुधायाः मधुरिमा संकोचनम् अहङ्कारं संकोचीकृत्य पुनः आनन्दं ददाति। एषा नन्द नन्दनस्य एष प्रेम, हे सुन्दरी हे नन्दिमुखी, एष प्रेम नन्द नन्दनस्य परप्रेम जस्य हृदि जागर्ति स एव तेनैव ज्ञायते स्फुटमस्य वक्रमधुरा विक्रान्तय, तेनैव स्फुटमस्य वक्रमधुरा तेनैव विक्रान्त ज्ञायन्ते स्फुटमेव ज्ञायन्ते स्फुटमस्य वक्रमधुरा तेनैव विक्रान्तय इति एवं रूपा भगवतः पराभक्ति तस्या भक्तेः प्रेम रूपा सार रूपा भवति भाव, तस्य भावस्य महाभाव रूपा श्री राधा ठाकुरानी जा श्रीकृष्णस्य अभिन्न तनुरूपा विद्यते। भारतीय ज्ञान परंपरायां यदा कदाचित् लक्ष्मीत्वेन जा उक्ता, सरस्वतीत्वेन जा प्रगीता, सशक्तित्वेन या गीता, अंबिकात्वेन जा प्रस्तुता, सर्वासां तासां शक्तीनाम् आधार रूपा आदिस्वरूपं श्री राधायामेव विद्यते। अतएव मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिवेद भारतीश्वरी प्रमाण शासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोद काननेश्वरी ब्रजेश्वरी ब्रजाधिपे श्री राधिके नमस्तुते इत्यादि स्तुति पुरस्सरं कविः भक्तः आत्मानं धन्यं मनुते। अतएव अस्मिन् अद्य अस्मिन् पुण्ये अहनि अस्मिन् प्रकरणे श्री राधा तत्व विमर्श इति विषयम् अंगीकृते इति प्रकरणम् अंगीकृत्य भवतां सविधे मया यत् सामान्यम् उपस्थापनं बिन्दुमात्रं कृतं तेन भवतां कर्णपटलं धन्यम् अधन्यम् इति न वक्तुं शक्नोमि। अहं तु सामान्यः पामर पाराटी अहं वर्ते, अतएव अहं तु धन्या इति कंठरवं सघोषं विनिवेदयामि। आचार्याः बुद्धेश्वर षडङ्गी महोदयाः बद्धाञ्जलिपुटेन प्रणम्यन्ते, धन्यवादेन तसा अभिनन्दनी क्रियन्ते मया, यतो हि मह्यम् इदं सौभाग्यम् एतैः दत्तम्। अतएव पुनः कदाचित् यदि सौभाग्यं भवेत् क्रमशः श्री राधायाः श्री राधिकायाः श्री राधा तत्त्वस्य विवेचनम् अस्माकं भवेदिति आशस्य इति अनुरोधं कुर्वाणा श्री राधिका राधा प्रेम सिंधु चरण कमल चंचरिका कदाचित् भवेयम् इति कामयमाना विरमामि विस्तरात्। जयतु संस्कृतं, जयतु भारतम्। धन्यवादाः आचार्याः। भवत्यः स्वल्पीयसा कालेन राधिकायाः राधा यत् निगूढं तत्त्वम् अत्र उपस्थापितवत्यः। तत्र न केवलं भागवतम् आश्रित्य तत्र उत्कलीय परंपरायां राधा तत्त्वं, वंगीय परंपरायां राधा तत्त्वम्, अपि च तत्र उपनिषदि यत् वर्तते राधा तत्त्वं तत् सर्वं भवत्यः स्वल्पीयसा कालेन स्थालीपुलाक न्यायेन अत्र उपस्थापितवत्यः। तत्र बहवः बिन्दवः आसन् भवतीनाम् आलोचनायां। तत्र ब्रह्मणः सर्वशक्तिमयत्वम् अस्मिन् प्रकरणे तत्र ब्रह्मणः सत् चित् आनंद स्वरूपं पुनश्च वस्तुतः ब्रह्मणः आनंद स्वरूपम् एव श्रेष्ठम् इति भवती प्रतिपादितवती। तत्र राधा ब्रह्मणः शक्ति स्वरूपा, यथा अग्नेः दाहिका शक्ति गंधचंदनयोः रिव यथा अभेद संबंधः तत्र विद्यते, तथैव राधा ब्रह्मणोः वा राधा कृष्णयोः यः संबंधः सः अभेद संबंध इति अत्र उपस्थापितवत्यः। तत्र योगमाया लादिनी शक्ति ब्रह्मणः
सम्बन्धिनी शक्ति भवति श्रीराधा। तत्र शिव शक्त्या युक्तो अस्मिन् प्रसंगे शंकराचार्येण अपि उक्तं, यदा शिवः शक्त्या युक्तो भवति तदा स किमपि स्पन्दितुं पारयति, अन्यथा स्पन्दितुमपि न पारयति, चलितुमपि न पारयति। तथैव भवति राधा तत्त्वं वा राधिका शक्ति स्वरूपा। काः ताः शक्तयः अस्मिन् प्रसंगे तत्र भवत्यः तत्र भगवतः पराशक्ति, स्वरूप शक्ति, तत्र माया शक्ति, बहिरंगा शक्ति, जीव शक्ति, अपरा शक्ति, विष्णु शक्ति, पराशक्ति, क्षेत्रज्ञ शक्ति, तटस्था शक्ति अस्मिन् विषये भवत्यः आलोचितवत्यः। तत्र अविद्या शक्ति, तृतीया शक्ति एवं प्रकारेण हलादिनी शक्ति, संविति शक्ति, एतासु शक्तिषु राधा श्रीराधा कीदृशी शक्तिरिति चेत् तत्र अस्मिन् प्रसंगे अपि अत्र आलोचना भवद्भिः महोदया विहिता। तत्र चित् शक्ति, तत्र सरस्वती अस्मिन् प्रसंगे यथा जनाः कथयन्ति सरस्वती कस्य पत्नी, ब्रह्मणः विष्णुः वा। अस्मिन् प्रसंगे अस्य समाधानम् अत्र तत्र भवति उपस्थापितवती। चित् शक्ति भवति सरस्वती, ब्रह्मणः ज्ञान शक्ति भवति सरस्वती, एवं प्रकारेण प्रेम स्वरूपा भवति श्रीराधा। राधनोति नाम साधयति कार्याणि इति राधा, अर्थात राधातः अच् प्रत्यय पुनः टाप् प्रत्यय, तत्र राधा शब्दस्य निष्पत्तिर्भवति। राध्यते नाम सर्वान् अभीष्टान् पूरयति जासा भवति राधा, अर्थात राधा भवति तेजस् स्वरूपा। तेजस् शब्देन अपि राधिका उच्यते। तत्र राधिका उपनिषदि तत्र वेदधात्री एवं प्रकारेण तत्र कथितमस्ति। राधा तापिनी उपनिषदि अपि राधिका लोकमातात्वेन प्रतिपादिता वर्तते, लोकजननी रूपेण प्रतिपादिता वर्तते। श्रीकृष्ण तनुरभिन्ना भवति राधा, अर्थात श्रीकृष्णः पृथक, राधिका पृथक इति वक्तुं न पारयामः। अस्मिन् प्रसंगे तत्र राधाकुण्ड विषये अपि अत्र भवति उपस्थापितवती। वायुपुराणे कथं राधा तत्त्वं वर्तते, तत्र राधिकया सह मदन मोहन, अर्थात यदा कृष्णः वा यदा भगवान् जगन्नाथः राधिकया सह युक्तो भवति तदा स मदन मोहनः भवति, अन्यथा राधिकां विना राधिका रहित मदन मोहित इति स भवति। अस्मिन् प्रसंगे तत्र उपस्थापितवत्यः। पुनश्च उत्कलीय परंपरायां श्रीराधा तत्त्वं वा राधिकायाः स्वरूपं, वंगीय परंपरायां राधा तत्त्वं, चैतन्य श्री चैतन्य दृष्ट्या राधा तत्त्वं, अपि च अस्माकं उत्कलीय जे सर्वे कवयः सन्ति ते सर्वे कवयः राधां वा श्रीराधिकां नीत्वा कथं कविताम्, आख्यानिकां वा आख्यायिकां तत्र ते रचितवन्तः। पुनश्च वंगीय कवयः अपि राधा तत्त्वम् आधारीकृत्य तत्र बहवः तत्र विषयाः रचितवन्तः। अस्मिन् प्रसंगे अत्र राधा तत्त्वं भवद्भिः अत्र प्रतिपादितम् इति हेतोः व्यासश्री परिवार पक्षतः भवतीनां कृते पुनः एकवारं साधुवादं कृतज्ञतां विनिवेदयामि। मन्ये अद्य वयं सर्वे भगवत् रसं पानं कृतवन्तः, वयं सर्वे भगवत् तत्त्वं ज्ञातवन्तः किञ्चित् अस्तु। तर्हि पुनः एकवारं व्यासश्री परिवार पक्षतः भवतीनां कृते साधुवादं व्याहरामि, अपि च कृतज्ञतां प्रकटयामि।